श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः। प्रभा अथवा नास्त्येव ध्वनीनां ग्रहणं वायवीयत्वात्। ध्वनिः वायवीयः वायवीयः इति यतः अस्मिन् ग्रन्थे वर्णः अन्यः ध्वनिः अन्यः इत्येवमेव एतावत्पर्यन्तं विचारः गच्छति। किञ्च वर्णः तावत् श्रोत्रेन्द्रियग्राह्यः इति उक्तं, ध्वनिः तावत् वायवीयः इत्युक्तम्। एवञ्च वायवीयः इत्युक्ते वायोः तत्र स्पर्शगुणेन साकमेव सम्बन्धः, परन्तु ध्वनिः वायवीयः इत्युच्यते। तत् कथम् इति पृष्टे वायुना यत् उत्पद्यते, यः उत्पद्यते सः ध्वनिः वायवीयः इत्युच्यते। तत् प्रातरेव उक्तं। संयोगेन वियोगेन प्रकृते तावत् विशिष्य मुखात् इत्युक्ते वायुः एव, प्राणवायुः एव अस्माकं सुषुम्नानाड्यां तत्र सञ्चरन् तत्तत् स्थानेषु तत्तत् स्थानानि संस्पृश्य यदा वायुः अभिव्यक्तः भवति तदानीं ध्वनिः इति ध्वनिः भवति। सामान्यतया वदामि, तत्र क्रमः विद्यते। वायुः मूर्धानम् आहत्य परावृत्य इत्येवं बहु विद्यते, तत्सर्वं त्यजामि। अथवा नास्त्येव ध्वनीनां ग्रहणम्। इतः पूर्वं तावत् श्रोत्रेन्द्रियेण ध्वनीनां ग्रहणं भवति, संयुक्तसमवायसम्बन्धः इत्युक्तम्। अस्मिन् पक्षे तावत् अथवा एतत् सर्वं त्यजतु। वायवीयत्वात्, यतः वायवीयः अस्ति, वायवीयत्वात् इत्युक्ते यतः आकाशधर्मः नास्ति, वायोः धर्मः अस्ति, अतः श्रोत्रेन्द्रियं कीदृशम् इत्युक्ते आकाशः एव। एवञ्च स्वगुणः नास्ति इति कृत्वा श्रोत्रेन्द्रियरूपः आकाशः ध्वनिं न गृह्णाति वायवीयत्वात्। परन्तु द्रुतादि संस्कृतं श्रोत्रेन्द्रियम् एकस्मिन्नपि गकारादौ संस्कारानुसारेण भेदं जनयति। इदानीं किं वदति? श्रोत्रेन्द्रियं विद्यते किल, श्रोत्रेन्द्रिये संस्कारः भवति। श्रोत्रेन्द्रियं नाम कः? आकाशः, कर्णविवरवर्ती आकाशः एव श्रोत्रेन्द्रियं। तत्र तावत् किं भवति? तत्र संस्कारः भवति, संस्कृतं भवति श्रोत्रेन्द्रियं, श्रोत्रेन्द्रिये संस्कारः भवति। केन सह संस्कारः भवति इत्युक्ते यः ध्वनिः विद्यते तेन ध्वनिना श्रोत्रेन्द्रिये संस्कारः भवति। श्रोत्रेन्द्रियं शब्दं तावत् स्वीकरोति इति न उक्तं, श्रोत्रेन्द्रियं ध्वनिं स्वीकरोति इति न उक्तं, परन्तु ध्वनिना श्रोत्रेन्द्रिये कश्चन संस्कारः भवति इति अङ्गीक्रियते। ध्वनिश्रवणेन इति वक्तुं शक्यते। श्रवणम् इत्युक्ते तत्र तत् स्यात्, अतः तथा न भवति। अतः संस्कारः इत्येव उच्यते। श्रवणम् इत्युक्ते तर्हि श्रोत्रेन्द्रियमेव ध्वनिं गृह्णाति, तर्हि श्रोत्रेन्द्रियस्य विषयः एव इति पुनः स एव क्लेशः। अतः एवञ्च यः शब्दः अत्र प्रयुज्यते स एव शब्दः तेनैव शब्देन तद्रीत्या एव अर्थः बोध्यः। நம்ம வேறு शब्दங்கள் கூடாது, அதனால தான்। परन्तु द्रुतादि संस्कृतं, द्रुतम् इत्युक्ते द्रुतधर्मः कुत्र विद्यते? ध्वनौ विद्यते। इत्युक्ते द्रुतं विलम्बितम् इत्येवं विद्यते। यदा तावत् ह्रस्वः विद्यते किल, तत्र किं शीघ्रम् इत्युक्ते किञ्चित् कालं तावत् दीर्घकालः विद्यते। इति तावत् त्रिमात्राकालः, ततोपि अधिकतया दीर्घः विद्यते। एतत् सर्वं किमित्युच्यते? द्रुतं विलम्बितं। द्रुतः ध्वनिः, विलम्बितः ध्वनिः। एवञ्च ध्वनौ एव किं विद्यते? द्रुतत्वं विद्यते, ध्वनौ एव विलम्बितत्वं विद्यते। एवञ्च विलम्बितध्वनिना श्रोत्रेन्द्रिये कश्चन संस्कारः भवति। द्रुतत्वविशिष्ट
धृतरूपेण ध्वनिना श्रोत्रेन्द्रिये कश्चन संस्कारः भवति अवगतं धृतादिसंस्कृतं श्रोत्रेन्द्रियम् एतच्च श्रोत्रं किं भवति गकारादि स्वीकरणवेलायां स्वसंस्कारानुगुणं स्वीकरोति एतत् कथं भवति वा कदाचित् एतद् भवति लौकिकं दृष्टान्तं वयमपि वदामः इदानीं तावत् पुरतः विद्यमानः नायकः अत्यन्तं सुन्दरः विद्यते परन्तु सेल् फोन् मध्ये फोटो विद्यते किल तत्र किं वदन्ति एते पिल्स् वा न पिक्सल्स् तावत् यदि न्यूनं विद्यते तदानीं सोपि तस्य सौन्दर्यमपि न्यूनं भवति यदि तावत् अतीव समीचीनं विद्यते तत्र इतोपि वस्तुतः सः कुरूपी स्यात् परन्तु अतीव सुन्दरः स्यात् फोटो मध्ये एवञ्च ग्रहण यत् तावत् ग्राहकं विद्यते तन्निष्ठधर्मानुरूपेणापि ग्राह्यपदार्थे भेदः भवति एवं भवतु इति वदति परन्तु धृतादिसंस्कृतं श्रोत्रेन्द्रियम् एकस्मिन् अपि गकारादौ इति विद्यते वा एवमस्ति गकारादौ इति गकारस्य ग्रहणं किमर्थं गौः इति तदर्थं स्यात् गकारादौ संस्कारानुसारेण भेदप्रत्ययं जनयति गकारे तावत् द्रुतत्वं मया न अनुभूयते अकारः अस्तु अकारादौ इति अस्तु अ इत्यत्र यदि तत्र ध्वनिसंस्कृत धृतत्वसंस्कारः श्रोत्रेन्द्रिये विद्यते तदानीं तत् श्रोत्रेन्द्रियं तावत् अ इत्येतत् धृतत्वेनैव स्वीकरोति अ इत्येवं स्वीकरोति यदि तत्र विलम्बितत्वं स्यात् तर्हि आ इति स्वीकरोति एवं परन्तु धृतादिसंस्कृतं श्रोत्रेन्द्रियम् एकस्मिन्नपि गकारादौ इति मम क्लेशः विद्यते अथवा कालान्तरे यदि संस्कारः यदा कर्म योश्च सोल्றேன் गकारादौ यतः गकारस्य भेदः एव नास्ति अकारस्य आ इति अस्ति तत्र यावल अनुनासिक अनुनासिक भेदेन यवलाः द्विधा इति तत्र तावत् भेदः अस्ति गकारे कः भेदः नास्ति गकारादौ संस्कारानुसारेण भेदप्रत्ययं जनयति इत्युक्ते भेदज्ञानं जनयति वस्तुतः सः स्वरूपी एव परन्तु पिक्सेल् समीचीनं नास्ति इति कारणात् कुरूपी इति प्रतीयते सः वस्तुतः सः स्वरूपः एवं यथैव हि गत्वादि जातिवादि वैशेषिकनये विद्यमानमेव नये अविद्यमानमेव शब्दः अल्पत्वं महत्त्वं च ध्वनिसंस्कारानुसारिण्या बुद्ध्या प्रतीयते तथा धृतादिकमपि श्रोत्रं प्राप्य क्षिप्रमन्यतः प्रयातेषु ध्वनिषु तत्संयोगरूपसंस्कारस्य श्रोत्रे अल्पकालम् अवस्थानात् शब्दोऽपि तत्क्षणे एव आविर्भूय तिरोभवन् धृतः इति गृह्यते तथा मध्यमः विलम्बितः इति मध्यमः विलम्बितः द्वयम् एतत् सर्वं रागे सङ्गीते भवति द्रुतकालः विलम्बितकालः मध्यमकालः इत्येवं सङ्गीते भवति अत्रापि एवं भवति किं वदति यथैव हि गत्वादि जातिवादि वैशेषिकनये इदानीं तत्र अविद्यमानमेव शब्दः अल्पत्वं महत्त्वं च ध्वनिसंस्कारानुसरण्या बुद्ध्या प्रतीयते इदानीं तावत् ते किम् अङ्गीकुर्वन्ति इत्युक्ते गत्वजातिम् अङ्गीकुर्वन्ति गत्वव्यक्तिं नाङ्गीकुर्वन्ति जातिः एव इत्युक्ते एवं वक्तव्यं तत्र एकं स्वीकुर्मः मृत् विद्यते मृदि तावत् यदा घटः मृदि तत्र मृद्भिः घटपदार्थः निर्मीयते शरावः अपि निर्मीयते तद्वत् अन्यत् किमपि चषकः अपि निर्मीयते एवं बहु निर्मीयते तत्र किं जातम् इत्युक्ते मृत् एका एव तस्यां मृदि यदा जातिसन्निवेशः तदानीं सा एव मृत् घटः इत्युच्यते सा एव मृत् शरावः इत्युच्यते किं जातं
वस्तुतः शरावः इति पदार्थः नास्ति। शरावत्वस्य यदा मृन्नाम्नि पदार्थे द्रव्ये योगः तदानीं शरावः इति उच्यते। परन्तु शरावव्यक्तिः नास्ति। शरावत्वम् इति जातिः एव अस्ति, घटत्वम् इति जातिः एव अस्ति। तद्वत् अन्यत् किमुक्तं, घटत्वं चषकत्वम् इति जातिः एव अस्ति। एवं रीत्या ते वदन्ति, किं वदन्ति, गत्वादिजातिवादिनः वैशेषिकाः, गत्वादिजातिवादिनः। तर्हि किं जातं, गकारः इति वर्णः नास्ति। एतावत्पर्यन्तं किं गकारः इति वर्णः विद्यते, तत्र तावत् एते ह्रस्वत्वादयः तत्र प्रतीयन्ते इति तथा वर्णितम्। इदानीं तावत् अन्यथा वर्ण्यते। गत्वादिजातिवादि वैशेषिकनये, वैशेषिकानां मते किं भवति, शब्दः अविद्यमानमेव अल्पत्वं महत्त्वं अविद्यमान एव शब्दः इति स्याद्वा, अविद्यमानमेव महत्त्वं च अल्पत्वं च ध्वनिसंस्कारानुसारिण्या बुद्ध्या अन्वयः न भवति। वैशेषिकनये अविद्यमानमेव शब्दोल्पत्वं तथा एव अस्ति। अविद्यमानमेव अल्पत्वं महत्त्वं च शब्दस्य अल्पत्वम् इत्युक्ते शब्दस्य अल्पत्वं महत्त्वं तद्ध्वनिसंस्कारः। शब्दस्य इति स्यात् इति वदसि वा? शब्दोल्पत्वं बरु अकारान्तशब्दं அது अविद्य तत्र अविद्यमानमेव अल्पत्वं महत्त्वं च बुद्ध्या प्रतीयते। एवञ्च शब्देल्पत्वम् इति साधु। शब्दे अविद्यमानमेव अल्पत्वं महत्त्वं च ध्वनिसंस्कारानुसारिण्या बुद्ध्या प्रतीयते। ध्वनिसंस्कारानुसारं बुद्ध्या न अल्पत्वं महत्त्वं च प्रतीयते। तथा द्रुतादिकमपि श्रोत्रं प्राप्य क्षिप्रं मन्यतः प्रयातेषु ध्वनिषु शब्दे इत्युक्ते साधु इति चिन्तयेऽहं। शब्दे किं भवति, शब्दः अस्ति, तत्र महत्त्वम् अल्पत्वम् इत्येतत् सर्वं तस्मिन् शब्दे। शब्दे इत्युक्ते सत्यं, वर्णरूपे शब्दे, पुनः तद्वदतु, वर्णरूपे शब्दे ध्वनिरूपे शब्दे। वर्णरूपे शब्दे अल्पत्वं महत्त्वम् इत्येतत् सर्वं कथं विद्यते, अविद्यमानं बुद्ध्या प्रतीयते। यद्यपि नास्ति तथापि बुद्ध्या अविद्यमानं किम् अस्ति तत् प्रतीयते। किं प्रतीयते, अल्पत्वं महत्त्वम् इत्यादि। तत्र कारणं किं, हेतुः कः इत्युक्ते ध्वनिसंस्कारः। ध्वनिसंस्कारम् अनुसृत्य, ध्वनिसंस्कारम् अनुसरति बुद्धिः। ध्वनिसंस्कारम् अनुसर्तुं शीलम् अस्याः अस्ति इति ध्वनिसंस्कारानुसारिणी बुद्धिः। ध्वनौ यः संस्कारः विद्यते तादृशसंस्कारम् अनुसृत्य बुद्धिः किं करोति इत्युक्ते शब्दे अविद्यमानम् अल्पत्वं स्वीकरोति। तदेव बुद्धिः इत्युक्ते तदेव किल। श्रोत्रेन्द्रियं न, बुद्ध्या इति, बुद्ध्या प्रतीयते। तत्र अत्र श्रोत्रेन्द्रियं न गृहीतं। संस्कारः कुत्र भवति, ध्वनिसंस्कारः तावत् ध्वनो विद्यमानः संस्कारः। ध्वनो विद्यमानं संस्कारम् अनुसृत्य बुद्धिः किं गृह्णाति, तत्र अल्पत्वविशिष्टः, तत्र शब्दे अविद्यमानं महत्त्वं, शब्दे अविद्यमानम् अल्पत्वं च स्वीकरोति। एवञ्च स्वीकरोति इति बुद्ध्या बुद्धिः स्वीकरोति इति अहम् उक्तवान्। बुद्ध्या अल्पत्वं प्रतीयते इति तत्र प्रयोगः। यथैव हि गत्वादिजातिवादिवैशेषिकनये अविद्यमानमेव शब्दे अल्पत्वं महत्त्वं च। अवगतं वा? वैशेषिकनये शब्दे इत्युक्ते तर्हि शब्दशब्देन
शब्दे वर्णः एव गृह्यते तदनन्तरम् अनन्तरं ध्वनिशब्दः आगच्छति किल यथैव हि गत्वादि जातिवादि वैशेषिकनये शब्दे अविद्यमानमेव अल्पत्वं शब्दे इत्युक्ते ध्वनिरूपशब्दे अविद्यमानमेव अल्पत्वं महत्त्वं च बुद्ध्या प्रतीयते बुद्ध्या कीदृशबुद्धिः ध्वनिसंस्कारानुसारिण्या किमर्थं बुद्धिः शब्दे अविद्यमानं यदि शब्दे अल्पत्वं नास्ति तर्हि कथं वा बुद्धिः तत् स्वीकरोति इत्युक्ते तत्र ध्वनिसंस्कारानुगुणं बुद्धिः तावत् प्रवर्तते शब्दशब्देन वर्णः स्वीक्रियते न अय्यो प्रथमतः वर्णः इत्येव ध्वनिः अन्यः तत्र ध्वनिः तावत् अन्यः शब्दः अन्यः शब्दे अल्पत्वं नास्ति शब्दः नाम कः वर्णरूपः शब्दः वर्णरूपे शब्दे अल्पत्वमपि नास्ति महत्त्वमपि नास्ति परन्तु बुद्धिः किं करोति वर्णरूपे शब्दे अल्पत्वं विद्यते इति बुद्धिः स्वीकरोति विद्यते इति किं स्वीकरोति महत्त्वं विद्यते इति बुद्धिः स्वीकरोति किमर्थम् अविद्यमानं पदार्थं बुद्धिः कथं वा स्वीकर्तुं शक्नुयात् इत्युक्ते संस्कारानुगुणं संस्कारः केन कृतः ध्वनौ यः संस्कारः तेन संस्कारेण अयं संस्कृतः इयं बुद्धिः संस्कृता अथवा इयं बुद्धिः ध्वनौ विद्यमान संस्कारम् अनुसरति ध्वनौ किं विद्यते अल्पत्वं विद्यते एव तर्हि तदनुसृत्य इयं बुद्धिः शब्देपि अल्पत्वम् अविद्यमानम् अल्पत्वं विद्यते इति स्वीकरोति तादृशः नास्ति ध्वनिः विद्यते ध्वनौ किं विद्यते ध्वनौ तावत् संस्कारः कश्चन संस्कारः स च संस्कारः कीदृशः इत्युक्ते तत्र महत्त्वं विद्यते वा तत्र ध्वनौ ध्वनिरूपशब्दे कश्चन संस्कारः तादृशसंस्कारम् अनुसृत्य इयं बुद्धिः किं करोति वर्णरूपशब्दे अविद्यमानं महत्त्वं स्वीकरोति एवञ्च बुद्धिः अविद्यमानं शब्दे अविद्यमानं महत्त्वं किमर्थं स्वीकरोति इति पृष्टे ध्वनौ विद्यमानसंस्कारम् अनुसृत्य एवं स्वीकरोति एवम् अन्येन यदि संस्कारः कीदृशसंस्कारः इदानीं पश्यतु इदानीं पुरतः शङ्खः श्वेतवर्णः अस्ति परन्तु अयं देवदत्तः वदति शङ्खः पीतः इति वदति स एव किञ्चित् कालानन्तरं शङ्खः रक्तः इति वदति शङ्खम् इति वक्तव्यं शङ्खः इति पुल्लिङ्गः तावत् निधिपरः शङ्खम् इति नपुंसकलिङ्गः तावत् तत्र जलदपरः वारिजपरः जलो यत् उत्पद्यते तत् एवञ्च किञ्चित् कालानन्तरं स एव शङ्खं तावत् रक्तवर्णम् इति वदति किञ्चित् कालानन्तरं तावत् अयमेव शङ्खं हरितवर्णम् इति वदति किमर्थम् इत्युक्ते चक्षुरिन्द्रियमेव गृह्णाति शङ्खस्य रूपं चक्षुरिन्द्रियं तदेव एकमेव चक्षुरिन्द्रियं देवदत्तस्य प्रथमहोरायां शङ्खं तावत् पीतवर्णम् इति चक्षुरिन्द्रियं गृह्णाति द्वितीयहोरायां रक्तवर्णम् इति गृह्णाति तृतीयहोरायां हरितं किमर्थम् इत्युक्ते संस्कारः कः संस्कारः इत्युक्ते प्रथमं तावत् पीतवर्ण उपनेत्रं सः धृत्वा दृष्टवान् द्वितीयहोरायां हरितवर्णम् उपनेत्रं दृष्ट्वा तृतीयहोरायां किमपि एवञ्च तेन उपनेत्रे किं विद्यते कश्चन संस्कारः उपनेत्रनिष्ठसंस्कारम् अनुसृत्य उपनेत्रनिष्ठवर्णम् अनुसृत्य चक्षुरिन्द्रियं शङ्खं पीतम् इति गृह्णाति तद्वत् वस्तुतः शङ्खे नास्ति पीतत्वं नास्ति रक्तत्वं नास्ति हरितत्वं नास्ति अविद्यमानं कथं वा अयं गृह्णीयात् इति पृष्टे संस्कारानुगुणं स च संस्कारः कुत्र विद्यते उपनेत्रे विद्यते एवञ्च तादृशसंस्कारम् अनुसृत्य तद्वत् अवगतं वा यथैव हि गत्वादि जातिवादी वैशेषिकनये
शब्दे अविद्यमानमेव अल्पत्वं महत्त्वं च ध्वनिसंस्कारानुसारिण्या बुद्ध्या प्रतीयते तथा इदानीं परन्तु एतत् किमर्थम् उक्तम् इत्युक्ते कः भेदः एतत् तावत् दृष्टान्तत्वेन उक्तं दृष्टान्ते तावत् बुद्धिः गृह्णाति इति उक्तम् एवञ्च ध्वनिसंस्कारम् अनुसृत्य श्रोत्रेन्द्रियं गृह्णाति इति न उक्तं ध्वनिसंस्कारम् अनुसृत्य बुद्धिः गृह्णाति इति उक्तं तथा यथावात् वैशेषिकनये उच्यते तद्वत् श्रोत्रेन्द्रियमपि किं करोति ध्वनिसंस्कारानुगुणम् इत्युक्ते ध्वनौ यत् द्रुतत्वं विद्यते तदनुसृत्य श्रोत्रेन्द्रियं किं करोति शब्दं वर्णरूपं शब्दं तावत् द्रुतं स्वीकरोति तत्र ध्वनौ यत् विलम्बितत्वं विद्यते तदनुसृत्य श्रोत्रेन्द्रियं गृह्णाति इति वयं वदामः अवगतं तथा द्रुतादिकमपि श्रोत्रं प्राप्य द्रुतादिकं किं तत्र द्रुतत्वादिकं ध्वनो विद्यते द्रुतः कः इत्युक्ते ध्वनिः द्रुतत्वं न अदलतार्को द्रुतः एवञ्च द्रुतादिकमपि इत्युक्ते द्रुतः ध्वनिः श्रोत्रं प्राप्य क्षिप्रम् अन्तः प्रयातेषु ध्वनिषु क्षिप्रं ध्वनयः अन्तः क्षिप्रम् अन्यतः प्रयातेषु ध्वनिषु तत्संयोगरूपसंस्कारस्य श्रोत्रे अल्पकालम् अवस्थानात् शब्दोऽपि तत्क्षणे एव आविर्भूय तिरोभवन् द्रुतः इति गृह्यते एवमेव कथा तावत् एवमेव चलति कथं द्रुतादिकमपि श्रोत्रं प्राप्य द्रुतादिकं किं करोति श्रोत्रं प्राप्नोति क्षिप्रम् अन्यतः प्रयातेषु ध्वनिषु तदानीं ध्वनयः सन्ति किल ते अन्यतः अन्यस्मिन् मार्गे ते क्षिप्रं गच्छन्ति तत्संयोगरूप संस्कारस्य तत्संयोगरूप इत्युक्ते ध्वनिसंयोगरूपसंस्कारस्य श्रोत्रे अल्पकालम् अवस्थानात् ध्वनिसंयोगरूपः संस्कारः श्रोते किञ्चित् कालमेव तिष्ठति अल्पकालम् अवस्थानात् शब्दोऽपि तत्क्षणे एव आविर्भूय शब्दः कः नित्यः इति वदामः किल वर्णरूपः शब्दः सः तत्क्षणे एव आविर्भूय एकस्मिन्नेव क्षणे आविर्भूय तिरोभवति तदानीं सः शब्दः किमित्युच्यते द्रुतः इति गृह्यते शब्दः नाम वर्णरूपशब्दः सः द्रुतः वस्तुतः सः द्रुतत्वं तत्र नास्ति इदेल्ल किमर्थम् एतावान् श्रमः इत्युक्ते अस्माभिः स्फोटविषये यद्यद् अङ्गीकृतं तत्सर्वं वर्णविषये अङ्गीक्रियते स्फोटः इत्युक्ते तावत् अनित्यः भवति स्फोटे अवयवः एव नास्ति तत्र सर्वं केवलं ध्वनि व्यञ्जकधर्माः एव तत्र प्रतीयन्ते कुत्र स्फोटेत् तदानीं तेषां वेदः नित्यः किल वेदः नाम शब्दरा इत्युक्ते वर्णराशिः एव किल वेदः एवञ्च एते वर्णाः तावत् अनित्याः इत्युक्ते नैव सन्ति वर्णाः इति अतः तन्मतं तावत् नाद्रियते अत्र परन्तु कथा एवं पुनः अहं वदामि तथा द्रुतादिकमपि श्रोत्रं प्राप्य क्षिप्रमन्यतः प्रयातेषु ध्वनिषु सत्सु ध्वनयः क्षिप्रं शीघ्रम् अन्यतः प्रयाताः अन्यतः गच्छन्ति के ध्वनयः ध्वनिषु तत्संयोगरूपसंस्कारस्य तत्र ध्वनिसंयोगरूपसंस्कारस्य श्रोत्रे अल्पकालम् अवस्थानात् द्रुतम् इत्युक्ते अल्पकालमेव संयोगः स्यात् संयोगः अल्पकालं विद्यते इति कारणात् शब्दोऽपि अल्पकालमेव आविर्भवति यदि तत्संयोगरूपसंस्कारः किञ्चित् दीर्घकालम् अवतिष्ठेत् तर्हि शब्दः अपि
दीर्घकालम् आविर्भूय तिरो भवेत् तत्र पश्यतु यथैव हि जातिवादी वैशेषिकनये अविद्यमानमेव शब्दे अल्पत्वं महत्त्वं च ध्वनिसंस्कारानुसारिण्या बुद्ध्या प्रतीयते अल्पत्वं महत्त्वम् इत्यादिकं बुद्ध्या यथा वा प्रतीयते तथा द्रुतादिकमपि इत्युक्ते द्रुतादिकम् अविद्यमानं द्रुतादिकम् अवगतं वा वर्णे अविद्य शब्दे वर्णरूपे शब्दे अविद्यमानं द्रुतादिकमपि तत्र श्रोत्रं प्राप्य क्षिप्रमन्यतः प्रयातेषु ध्वनिषु तत्संयोगरूपसंस्कारस्य तत्र संयोगरूपसंस्कारस्य श्रोत्रे अल्पकालम् अवस्थानात् संस्कारः कियत्कालं तिष्ठति अल्पकालं तिष्ठति अतः शब्दः अल्पकालम् आविर्भूय नश्यति शब्दः नाम वर्णरूपः शब्दः यदि संस्कारः दीर्घकालं तिष्ठेत् तर्हि वर्णरूपः शब्दः अपि दीर्घकालम् इत्युक्ते तत्कालानुरोधेन दीर्घकालम् आविर्भूय तिरो भवेत् एवम् अङ्गीक्रियते तथा उच्यते नाम अभिव्यक्तिर्भवति तदनन्तरं तिरोभावनं भवति सत्यं उत्पत्तिः नास्ति परन्तु अस्माकं स्फोटविषये अपि अभिव्यक्तिः एव अस्माभिः अङ्गीक्रियते उत्पत्तिः यदि अङ्गीक्रियते तर्हि एतादृशकथा सर्वापि कथा व्यर्था स्यात् यतः उत्पत्तिः इत्युक्ते तर्हि अनित्यः एव स्यात् केवलम् अयमेव भेदः स्फोटः इति अस्माभिः अङ्गीक्रियते तैः तावत् वर्णः इति अङ्गीक्रियते परन्तु अत्र वाक्ये तावत् संशयः अस्ति मम यथैव हि गत्वादि जातिवादि वैशेषिकनये इत्युक्तं तर्हि वैशेषिकाः गत्वादि जातिम् एव अङ्गीकुर्वन्ति व्यक्तिं न इति उक्तं किल परन्तु प्रकृते व्यक्तौ एव इत्युक्ते वर्णरूपशब्दव्यक्तौ एव किं धृतत्वादीनाम् आभासः इति उक्तं किल आभासः इत्यपि न उक्तं तत्र पूर्वपक्षापेक्षया अस्मिन् पक्षे अयं भेदः तत्र तावत् इतः पूर्वं प्रतिपादितपक्षे वर्णरूपे शब्दे धृतत्वस्य अवभासः इत्युक्तम् इदानीं तावत् अवभासः न उन्नुடைய கேமரா கொஞ்ச நேரம் தாண்டா வாங்குறதுன்றான் श्रोत्रेन्द्रियं तावत् अकारम् अल्पकालमेव स्वीकरोति किं कारणं श्रोत्रेन्द्रिये कश्चन संस्कारः जातः संस्कारानुरोधेन पश्यतु धृतत्वं तावत् शब्दे जातम् इति न अङ्गीकरोति शब्दे धृतत्वं जातं शब्दे तावत् किं विलम्बितत्वं जातम् इति तथा न अङ्गीकरोति धृतत्वं कुत्र विद्यते ध्वनो विद्यते तादृशध्वनिसंस्कारानुसारेण श्रोत्रेन्द्रियं किं करोति किञ्चित् कालमेव आकारं स्वीकरोति तदानीम् अकारः ह्रस्वः इत्युच्यते ह्रस्वत्वं कुत्र नास्ति वर्णे ह्रस्वत्वं नास्ति स्वीकार तत्र ग्रहणकं यद्विद्यते ग्राहकं यद्विद्यते तत्र एव किं स्वल्पकालमेव ग्रहणमासीत् इति कृत्वा ஏன்டா நான் ரொம்ப நேரம் நிந்தனை நீ ஏன் என்னை எடுக்கலன்னா ஃபோட்டோ 2 நிமிஷம் தான் எடுக்கும் அதுக்கு மேலே நிற்காதுன்னா நமக்கு 20 நிமிஷம் ஒரு கேமரா இருந்துருப்பார் அது மாதிரி 1 மணி நேரம் பாட சொன்னாலும் 20 நிமிஷத்தில் ஆஃப் ஆகிடும் அது புரிஞ்சுதா இந்த பட்சத்தில் அப்போ சப்தம் வந்து ஒன்றும் இல்லை அதில் எந்த விதமான விகாரத்துக்கும் வாய்ப்பு இல்லை இதெல்லாம் ரைட்டு ஆனால் ஆரம்பத்தில் சொல்லும் பொழுது அவள் கத்வ ஜாதிவாதின்னு சொல்லிட்டு இப்போ சப்தே அல்பத்வம் மகத்துவம் அப்படின்னா அப்போ புத்தியா பிரதீயத்தேன்னும் பொழுது அப்போ அவித்தியமானமான மகத்துவம் அல்பத்வம் அதெல்லாம் வந்து யார் ஒத்துக்கிறானோ அவன் எப்படி ஜாதிவாதி ஆகணும் ஜாதிவாதின்ற வந்து அதை சத்தியம் தானே ஒத்துக்கணும் அந்த இடம் மட்டும்தான் கொஞ்சம் யோசித்து சொல்கிறேன் அங்கே மட்டும்தான் எனக்கு இடிக்கிறது यथैव हि गत्वादि जातिवादि वैशेषिकनये
अविद्यमानमेव शब्दे अल्पत्वं महत्त्वं च ध्वनिसंस्कारानुसारिण्या बुद्ध्या प्रतीयते तथा द्रुतादिकमपि श्रोत्रं प्राप्य क्षिप्रम् अन्यतः प्रयातेषु ध्वनिषु तत्संयोगरूपसंस्कारस्य श्रोत्रे एवञ्च संस्कारः किन्निष्ठः ध्वनिनिष्ठः संस्कारः ध्वनौ किं विद्यते क्षिप्रत्वं विद्यते ध्वनौ किं विद्यते द्रुतत्वं विद्यते இப்போ என்ன சொன்ன கொஞ்ச நேரத்துக்கு முன்னாடி क्षिप्रत्वं சொன்னோம்னா சரி ध्वनौ किं विद्यते विलम्बितत्वं विद्यते एतत् सर्वम् एव ध्वनिनिष्ठधर्माः एवञ्च तादृशसंस्कारः एव तत्र विद्यते संस्कारेण संस्कृतं भवति श्रोत्रेन्द्रियं यदा तथा श्रोत्रेन्द्रियं संस्कृतं विद्यते तदानीं तत् संस्कारानुसारं तावत् अकारः किञ्चित् कालं प्रकाशते ध्वनिजन्यसंस्कारः श्रोत्रेन्द्रिये यदि द्रुतरूपः तर्हि अकारः अपि द्रुतः यदि ध्वनिजन्यसंस्कार ध्वनिनिष्ठ विलम्बितत्व रूप धर्मेण जातः संस्कारः श्रोत्रेन्द्रिये यदि विलम्बितत्वरूपः तदानीं वर्णः कथं भवति विलम्बितः भवति एवं रीत्या வேறு ஏதாவது ஒரு எடிஷன் இருந்தாலும் கொஞ்சம் பார்க்கணும்டா கொஞ்சம் இவ்வளோ தப்பு இருக்க மாதிரி இருக்கா ததா துருதாதிகமப்பி ஸ்ரோத்திரம் பிராப்பிய க்ஷிப்ரமன்யத பிரயாத்தேஷு இந்த பட்சம் ஏன் போட்டார்னு அதுவும் எனக்கு புரியல க்ஷிப்ரமன்யத அதுக்காகவா சரி கரெக்ட் ஏன்னா க்ஷிப்ரமன்யத பிரயாத்தேஷு ध्वनिषु इत्युक्ते ध्वनिः तावत् अदा करेक्ट् ध्वनिः विद्यते किल ध्वनौ किं विद्यते द्रुतत्वं विद्यते तादृशद्रुतत्वविशिष्ट ध्वनिना श्रोत्रेन्द्रिये किं भवति द्रुतत्वसंस्कारः भवति इति उक्तवान् किल तर्हि द्रुतत्वसंस्कारः कस्य द्वारा प्राप्नोति श्रोत्रेन्द्रियं ध्वनिद्वारा एव किल तर्हि ध्वनिप्रत्यक्षं श्रोत्रेन्द्रियस्य भवति इति भवति किल तर्हि श्रोत्रेन्द्रियग्राह्यः ध्वनिः इति पूर्वं यः पक्षः उक्तः स एव पुनः आगच्छेत् अतः किं वदति क्षिप्रम् अन्यतः प्रयातेषु ध्वनिषु इत्युक्ते ध्वनिः तावत् दूरतः स्थित्वा श्रोत्रेन्द्रिये संस्कारं जनयति परन्तु श्रोत्रेन्द्रियेण साकं ध्वनीनां सम्बन्धः न भवति अन्यत्र गच्छन्ति इत्यर्थः அது ஏன்னா அது அந்த பட்சத்தை போட்டான்னு அது யோசிச்சு புரிஞ்சுதாப்பா यदि श्रोत्रेन्द्रिये यः द्रुतत्वसंस्कारः तं संस्कारं ध्वनिः एव श्रोत्रेन्द्रियेण साकं संयुज्य जनयति तदानीं किं भवति ध्वनीनां श्रोत्रेन्द्रियेण साकं कः सम्बन्धः इति प्रश्नः स्यात् तर्हि किं संयोगसम्बन्धः वा एवञ्च सः तावत् वायवीयस्य ध्वनेः श्रोत्रेन्द्रियग्राह्यत्वं न भवति तर्हि कः सम्बन्धः अतः किं वदति अन्यतः प्रयातेषु ध्वनिषु इति वदति अन्यथा एवञ्च एवं அப்படி போயிட்டு நம்ம பால்காரன் பத்திரிகாரன் அப்படி தூக்கி போட்டு வரான் பார் இந்த மாதிரி ஸ்ரோத்ரேந்திரியத்துக்கு விஷயமாக ஆகாது அது எது துவனி ஆனால் என்ன ஸ்ரோத்ரேந்திரியத்தை சம்ஸ்காரத்தை மட்டும் உண்டு பண்ணுமா அதுக்காக தான் க்ஷிப்ரம் அந்யதः பிரயாத்தேஷு ध्वनिषु தத் संयोगरूप संस्कारस्य तत् संयोगरूप संस्कारस्य इत्युक्ते एदके द्रुतादि संयोग रूप संस्कारस्य श्रोत्रे अल्पकालम अवस्थानात् द्रुतं न अल्पकाल अवस्थितिः दा द्रुतत्वम् अल्पकालम अवस्थानात् शब्दोपि तत्क्षणे एव आविर्भूय तिरोभवन् द्रुतः इति गृह्यते यदि किञ्चित् विलम्बेन गृह्यते तदानीं विलम्बः शब्दः विलम्बितः शब्दः इत्येवं प्रतीतिः स्यात् तथा मध्यमः शब्दः इत्युक्ते मध्यमः वर्णरूपशब्दः मध्यमः विलम्बितः वर्णरूपशब्दः अवगतं वा युक्तः व्यञ्जकधर्माणां द्रुतादीनां व्यङ्ग्ये शब्दे भ्रान्त्या समारोपः इति इदानीं तावत् धर्माः द्रुतत्वं विलम्बितत्वम् एतत् सर्वं कुत्र विद्यते व्यञ्जकध्वनिषु विद्यते व्यञ्जकध्वनिषु विद्यमान
द्रुतत्वादिकं व्यङ्ग्ये शब्दे अस्माभिः आरोप्यते इति तावत् युक्तमेव परन्तु अत्र पश्यतु इङ्गे एन्नन्नल्लाम् अवर विळयाडिरुक्कारु ஞாபகம் वच्चुकணும் पुनः एकवारं वदामि इदानीम् अस्मिन् पक्षे अद्य यत् पाठितं तत्र किम् अस्ति इत्युक्ते प्रथमं तावत् व्यञ्जके विद्यमानः धर्मः व्यङ्ग्ये आरोप्यते प्रथमं तावत् अवभासते इत्युक्तम् अवभासते नाम सः धर्मः तत्र आगच्छति इत्यर्थः अनन्तरं तावत् तत्र न आगच्छति परन्तु अस्माभिः तावत् गृह्यते इति उक्तम् आरोपः इति इदानीं किम् उक्तं वस्तुतः शब्दे व्यङ्ग्यत्वं शब्दे द्रुतत्वं शब्दः नाम कः वर्णरूपशब्दः वर्णरूपशब्दे द्रुतत्वं विलम्बितत्वम् एतत् सर्वं नास्ति श्रोत्रेन्द्रियं विद्यते किल तत् किञ्चित् कालं यदि वर्णं गृह्णाति वर्णरूपं शब्दं गृह्णाति तदानीं वर्णः द्रुतः इत्युच्यते सः किञ्चित् कालं सः दीर्घकालं यदि तदपेक्षया पूर्वापेक्षया यदि दीर्घकालं वर्णरूपं शब्दं गृह्णाति तदानीं सः वर्णः तावत् विलम्बितः इत्युच्यते अस्मिन् पक्षे किम् इत्युक्ते शब्दे कोऽपि धर्मः नारोपितः நீ அங்கே 10 லிட்டர் இருக்கு நீ ஒன்ட்ட 1 லிட்டர் வாங்குற அளவுக்கு தான் பாத்திரம் இருக்குது அவ்வளோதான் அப்போ त्वया तावत् एकमेव लिटर् स्वीकृतम् इत्युक्ते तत्र 1 लिटर् विद्यते इति नार्थः तव समीपे तावत् पात्रं परिमाणं तावदेव एवञ्च इन्द्रियग्रहणानुरोधेन वर्णे विलम्बितत्वं द्रुतत्वम् इत्यादि इति किमर्थं वा इन्द्रिये तादृशधर्मः इत्युक्ते किञ्चित् कालपर्यन्तमेव ग्रहणं विलम्बेन तस्य ग्रहणम् एतादृशधर्मः एतादृशव्यापारः इन्द्रिये कथं जातः इति पृष्टे तत्तावत् व्यञ्जकध्वनिनिष्ठद्रुतत्वानुरोधेन तदनन्तरं व्यञ्जकध्वनेः ध्वनौ किं विद्यते द्रुतत्वं विलम्बितत्वम् इत्यादिकं विद्यते व्यञ्जकध्वनेः श्रोत्रेन्द्रियेण साकं कथं सम्बन्धः इत्युक्ते सम्बन्धे स्वीकारे दोषः भवति अतः सम्बन्धः नास्ति केवलं सः अत्र आगत्य द्रुतत्वं तत्र तावत् प्रक्षिप्य ध्वनिः अन्यत्र गच्छति इत्येवम् उक्तम् புரியுதா பிரக்ரியை இப்போ புரிஞ்சுதா மறுபடியும் இந்த வரி திருப்பார் யதைவ ஹி கத்வாதி ஜாதிவாதி வைசேஷிகநயே अविद्यमानमेव शब्दे अल्पत्वं महत्वं च ध्वनि संस्कारानुसारिण्या बुद्ध्या प्रतीयते तथा द्रुतादिकमपि श्रोत्रं प्राप्य द्रुतादिकं श्रोत्रं प्राप्य द्रुतादिकं द्रुतत्वादिकं சொல்லணும் அதான் द्रुतत्वादि धर्म विशिष्ट द्रुतादि ध्वनयः அப்படின்னு வச்சுக்கலாம் श्रोत्रं प्राप्य போன உடனே என்ன எடுத்துனா क्षिप्रम अन्यतः प्रयातेषु ध्वनिषु அந்த द्रुतत्वத்தை மட்டும் அங்க போட்டுட்டு ध्वनिலாம் அன்னட போயிடுதுன்னார் ஏன் இது மாதிரி ஒத்துக்கணும் வாயவீகம் சம்பந்தம் வராதுன்னு அந்த கேள்விக்காக எல்லாம் நீ ஒன்று யோசிச்சேன்டா ஒரு பிரதானமாக ஒரு நியமத்தை அவள் ஒத்துன்றா எல்லா சாஸ்திரக்காரனும் அந்த நியமத்துக்கு வந்து பின்னாடி பின்னாடி சிரமம் வரும்பொழுது இவா இது மாதிரி கொஞ்சம் அப்படி மாற்றி சொல்கிறது क्षिप्रम अन्यतः प्रयातेषु ध्वनिषु तत् संयोग रूप संस्कारस्य இது அந்த ध्वनिजन्य संस्कार ध्वनिजन्य ध्वनि संयोग रूप संस्कारस्य श्रोत्रे अल्पकालम अवस्थानात् ஏண்டா கொஞ்ச காலம்னா உனக்கு வந்து போட்டவன் கொஞ்சம் தான் போட்டான் அவனுக்கு அவஸ்தானாத் शब्दोपि तत्क्षणे एव आविर्भूय तिरोभवन् द्रुतः इति गृह्यते எல்லாம் எதுக்காக சாதிச்சார் சப்தம் வந்து நித்தியம்தான்றதுக்கு நம்ம பட்சத்தில் என்னன்னா அந்த அது கூட ஒரிஜினல் இல்லைடா கான்றதே ஒரிஜினல் இல்லைன்னு வந்துடும் உனக்கு ஸ்போட்டம் தான் வெத்து பேப்பரில் தான்டா உருவத்தை கொடுத்தான்னா இங்கே வெத்து பேப்பரில் அந்த பேப்பர்லேயே ஒரு ஷைனிங் இருக்கவே தான் பளபளா வந்ததுன்றான் அதுவும் நம்ம சொல்கிறோமே பிரிண்ட் அவுட் எடுத்த உடனேவே ஒரே பிரிண்ட் அவுட் தான் ஒரே பிரிண்டிங் மிஷின் தான் பேப்பர் வித்தியாசம் இந்த மாதிரி உனக்கு குவாலிட்டி வித்தியாசம் வருது அப்போ அந்த குவாலிட்டி டிஃப்ரென்ஸ்க்கு யார் காரணம்னா பேப்பரும் காரணம் சரியா குவாலிட்டி டிஃப்ரென்ஸ்க்கு பேப்பரும் காரணம் இது என்ன பட்சம்னா இந்த பட்சம் நம்ம பட்சம் என்ன தெரியுமா ஸ்போட்டம் ஒன்று தான்
பேப்பர் எல்லாம் ஒரே பேப்பர் தான்டா உனக்கு வந்து பிரிண்டரில் இருக்கக்கூடியது தான் பேப்பரில் தெரியும் அப்படின்னு சொல்லிட்டு அது ஸ்போட்டம். ஏன்னா ஸ்போட்டம் எப்போதும் ஒரே மாதிரி தான் இருக்கும். இல்லை பேப்பருக்குன்னு ஒரு குவாலிட்டி உண்டு, பிரிண்டருக்குன்னு ஒரு குவாலிட்டி உண்டு, ரெண்டும் சேருன்றது இவாள்லாம் சொன்னது. என்ன அப்படின்னா பேப்பர் மாதிரி சொல்கிறது வர்ணரூபமான துவனி, பேப்பர் மாதிரி சொல்கிறது பேப்பருக்குன்னு ஒரு குவாலிட்டி உண்டுன்றியா. அப்போ வந்து பேப்பர் மாதிரியே குவாலிட்டியோடு சேர்ந்த பேப்பர் இருக்கிற மாதிரி வர்ணரூபமான சப்தம். அதில் என்ன ஆகும், துவனியினுடைய பிரிண்டர்னுடைய ப்ளஸ்ஸோ மைனஸோ அதில் பிரதிபலிக்கும். அதை நாம் ஹ்ரஸ்வாக்காரம் அப்படின்லாம் சொல்கிறது. புரியுதா? இப்படி லௌகிக திருஷ்டாந்தம் புரிஞ்சுத்தில்ல இது. யுக்தா வியஞ்சக தர்மாணாம் திருதாதீனாம், व्यंजक धर्माणाम द्रुतादीनाम, व्यंजक धर्माणाम द्रुतादीनामனர். அப்போ द्रुत शब्दம் வந்து தர்மபரமாக தான் யூஸ் பண்ணியிருக்கார், தர்மிபரமாக இல்லை. சரியா? व्यंजक धर्माणाम द्रुतादीनाम व्यंग्ये शब्दे भ्रांत्या समारोपः युक्तः. புரியுதா? இது வரும் பிராந்தியா சமாரோபா இங்கே. ஏன்னா இங்கே சமாரோபான்னு சொன்னார். இப்போ நாம் கொஞ்ச நேரத்துக்கு முன்னாடி பார்த்து சமாரோபம் கூட இல்லை, நீ கிரகணம் பண்ணதை அப்படி கிரகணம் பண்ண. புரிஞ்சா? அதாவது உனக்கு கெப்பாசிட்டி அல்பகாலம் இருந்ததுனால நீ அல்பகாலம் கிரகணம் பண்ண, அந்த பட்சம் இது. ததா மத்தியமஹா விலம்பிதா இது. இதெல்லாம் எடுத்தால் நச்ச கதம் அனவகதேஷு நாதேஷு தத் தர்ம பிராப்தி வியங்கியேஷு சப்தேஷு இது வாச்சியம். யதா உடனே அடுத்த கேள்வி, நீங்கள் கதை நல்லா இருக்குப்பா. அதாவது துவனீனாம் ஸ்ரோத்ரேந்திரியன சாக்கம் சம்பந்தா ந பவதி. எங்கேயோ பார்க்குறேன், துவனீனாம் ஸ்ரோத்ரேந்திரியன சாக்கம் சம்பந்தா ந பவதி பரந்து துவனிகத தர்மாணாம் திருதாதீனாம். நான் திருதத்வம்னா இங்கே திருதாதியே போட்டார். அப்போ திருதாதீனாம் तत्र व्यंग्ये शब्दे वर्णरूपे शब्दे तस्य आरोपः तत् कथं. वस्तुतः एतत् सर्वं द्रुतादिधर्माः धर्मान् कः तावत् तत्र प्रापयति. ध्वनिः एव किल, ध्वनिः तत्र न गच्छति परन्तु धर्मं प्रापयति. तत् कथम् इति पृच्छति. ननु न च कथम् अनवगतेषु नादेषु, नादः नाम ध्वनिः, तत्र श्रोत्रेन्द्रियं नादं न जानाति परन्तु नादनिष्ठधर्मेण श्रोत्रेन्द्रिये कश्चन संस्कारः भवति. एतत् कथं நமக்கே வர வேண்டியது தான். அதுதான் அவர் என்ன பண்ணுறாங்க, க்ஷிப்ரம் அந்நத பிரயாத்தேஷு துவனிஷுன்னார். இது சொன்னவர்கிட்ட நீ சொன்னதெல்லாம் புரிஞ்சு அதை நடக்குமான்னு இப்போ கேள்வி கேட்டான். கதம் அனவகதேஷு நாதேஷு तद् धर्म प्राप्ति व्यंग्येषु शब्देषु तद् धर्म प्राप्ति द्रुतादि धर्म प्राप्ति कथम् इति न च वाच्यम्. केள்வி கேட்குறியா? न तथा न वाच्यम्. अन्यत् किञ्चित् कञ्चन दृष्टान्तं प्रदर्शयामि. एन्नान्नार यथा पित्तादि दोष दूषितं रसनेन्द्रियं मधुरगतं मधुरत्वम् अगृह्णदेव मधुरं तिक्तत्वेन गृह्णाति. यथा वा चक्षुरिन्द्रियं पित्तगतं पीतत्वम् अगृह्णदेव शङ्खगतं श्वेतत्वं पीतत्वेन गृह्णाति. तथा ध्वनिगतान् द्रुतादीन् अगृह्णदेव ஸ்ரோத்ரம் திருத்தத்வாதினா சப்தம் பிரதிபத்தியதே அப்படின்னு ஒரு உதாரணம் கொடுத்தார். என்ன கொடுத்தார்? கிமிதி சேத்து. இப்போ நீங்கள் என்ன சொல்ல வர, என்ன கேள்வி கேட்டது என்ன? ஸ்ரோத்ரேந்திரியம் தாவத் ஸ்ரோத்ரேந்திரியஸ்ய ध्वनिना साकं ध्वनिरूपे शब्देन साकं सम्बन्धः नास्ति परन्तु श्रोत्रेन्द्रियं किं करोति इत्युक्ते व्यङ्ग्ये वर्णरूपे शब्दे श्रोत्रेन्द्रियस्य ध्वनिरूपशब्देन साकं सम्बन्धः नास्ति. यदि सम्बन्धः नास्ति तर्हि श्रोत्रेन्द्रियस्य ध्वनिरूपशब्दे
विद्यमान द्रुतादिधर्मेणापि सम्बन्धः नास्ति द्रुतादिधर्मेण सम्बन्धः नास्ति परन्तु इदं श्रोत्रेन्द्रियं किं करोति इत्युक्ते व्यङ्ग्ये वर्णरूपे शब्दे द्रुतधर्मं तावत् किम् आरोपयति शब्दे तत्र वर्णरूपे शब्दे द्रुतादि धर्मान् तावत् व्यञ्जयति बोधयति तत् कथं तव इत्युक्ते श्रोत्रेन्द्रियस्य ध्वनिरूपशब्देन साकं सम्बन्धः नास्ति परन्तु तन्निष्ठा द्रुतत्वादि अनुरोधेन श्रोत्रेन्द्रियं शब्दे द्रुतत्वम् आरोपयेत् तेन सम्बन्धः नास्ति परन्तु तन्निष्ठ विलम्बितधर्मानुरोधेन श्रोत्रेन्द्रियं वर्णरूपे शब्दे विलम्बितधर्मं तावत् प्रापयति तत् कथम् उदाहरणं वदति पश्यतु इदानीं प्रथम उदाहरणं किं तत् इदानीं रसनेन्द्रियं विद्यते रसनेन्द्रियं कथं विद्यते पित्तदोषदूषितं विद्यते तत् समीचीनं नास्ति अन्यद् वदामि यथा वा चक्षुरिन्द्रियं पित्तगतं पीतत्वम् अगृह्णदेव शङ्खगतं श्वेतत्वं पीतत्वेन गृह्णाति एकम् उदाहरणम् इदानीं तावत् चक्षुरिन्द्रियं विद्यते यदा तावत् वातं पित्तं कफम् इति वदामः किल तत्र यदा पित्तम् अधिकं भवेत् तदानीं शङ्खमपि पीतवर्णमेव प्रतीयेत इदानीं चक्षुरिन्द्रियं विद्यते पित्तम् इति एकं विद्यते पित्ते पीतवर्णः विद्यते चक्षुरिन्द्रियस्य पित्तेन द्रव्येण साकं सम्बन्धः नास्ति यदि चक्षुरिन्द्रियस्य पित्तेन द्रव्येण साकं सम्बन्धः नास्ति तर्हि पित्तद्रव्यगतपीतरूपेणापि सम्बन्धः नास्ति तथापि चक्षुरिन्द्रियं किं करोति शङ्खे विद्यमानं शुक्लत्वं पीतत्वेन ग्राहयति कारणं किं पित्तगतपीतत्वं विद्यते किल सम्यक् पश्यतु पित्तगतपीतत्वमेव चक्षुरिन्द्रियं किं कारयति श्वेतं शङ्खं पीतत्वेन ग्रहीतुं किं प्रेरयति पित्तगतं पीतत्वं पीतवर्णः अवगतम् एवञ्च इदानीं किमर्थं चक्षु इदानीं तव शङ्खं तावत् पीतं त्वया गृहीतं चक्षुरिन्द्रियेण शङ्खं तावत् किमर्थं पीतं गृहीतम् इति पृष्टे कारणं किं वदामः पित्तगतपीतवर्णः इति परन्तु पित्तेन साकमपि चक्षुरिन्द्रियस्य सम्बन्धः नास्ति पीतवर्णेनापि सम्बन्धः नास्ति तथापि पित्तगतपीतवर्ण अनुरोधेन एव चक्षुरिन्द्रियं किम् अकरोत् शङ्खे विद्यमानं श्वेतवर्णं पीतवर्णत्वेन गृहीतवत् एवमेव श्रोत्रेन्द्रियस्य ध्वनिरूपशब्देन साकं सम्बन्धः यद्यपि नास्ति अत एव ध्वनिरूपशब्दनिष्ठद्रुतधर्मेणापि सम्बन्धः नास्ति तथापि तद्वशात् तेन हेतुना यथा वा प्रकृते पित्तेन हेतुना एव चक्षुरिन्द्रियं शङ्खं पीतत्वेन गृहीतवत् तद्वत् ध्वनिरूपशब्देन साकं श्रोत्रेन्द्रियस्य सम्बन्धः नास्ति
अत एव ध्वनिरूप शब्दनिष्ठ द्रुतधर्मेणापि सम्बन्धः नास्ति तथापि तेनैव हेतुना इत्युक्ते तत्र ध्वनिरूप शब्देन एव हेतुना शब्द संस्कारानुरोधेन एव यथा वा प्रकृते पित्तरूप संस्कारेण पित्तनिष्ठ पीतत्वेन हेतुना चक्षुरिन्द्रियं शङ्खे विद्यमानं श्वेतत्वम् अपहाय त्यक्त्वा तत्र पीतत्वमेव चक्षुरिन्द्रियं तावत् अबोधयत् तद्वत् श्रोत्रेन्द्रियस्य केन साकं सम्बन्धः आवश्यकः न ध्वनिरूपशब्देन साकं सम्बन्धः नावश्यकः तथापि ध्वनिनिष्ठविलम्बितधर्मानुरोधेन एतत् किं कुर्यात् शब्दे व्यङ्ग्ये शब्दे यद्यपि द्रुतत्वं नास्ति अविद्यमानं द्रुतत्वं विद्यमानमेव इदं बोधयेत् भ्रान्तिः अस्मिन् पक्षे किम् इत्युक्ते शब्दे आरोपः स्पष्टं विद्यते व्यङ्ग्ये तत्र द्रुतत्वं अथवा द्रुतधर्मः विलम्बितधर्मः इति आरोपिताः एवञ्च भ्रान्तिः इति स्पष्टम् अवगतं वा यथा वा चक्षुरिन्द्रियं पित्तगतं पीतत्वं अगृह्णादेव शङ्खगतं श्वेतत्वं पीतत्वेन गृह्णाति तथा ध्वनिगतान् द्रुतादीन् अगृह्णादेव श्रोत्रं द्रुतादित्वेन शब्दं प्रतिपद्यते अवगतं तदेव उदाहरणं पश्यामः तद् मम समीचीनं न भाति समीचीनम् इत्युक्ते शब्दाः तथा सन्ति पित्तदोषदूषितं रसनेन्द्रियं मधुरगतं मधुरत्वम् अगृह्णदेव मधुरं तिक्तत्वेन गृह्णाति इदानीम् एवं स्वीकर्तव्यम् इदानीम् अत्रापि इदानीं तावत् यदा तावत् पित्तम् अधिकं भवति तदानीं चक्षुरिन्द्रियमपि किं करोति रूपम् अन्यथा स्वीकरोति रसनेन्द्रियमपि किं करोति रसम् अन्यथा स्वीकरोति सर्वम् एवमेव किं कारणं पित्तमेव तर्हि एवं पश्यतु इदानीं मम स्पष्टता जाता इदानीं ज्वरः आगतः पित्तम् अधिकं जातं तेन किं भवति रसनेन्द्रियं विद्यते किल तत्र रसनेन्द्रिये गुडं निक्षिपति गुडपदार्थस्य रसनेन्द्रियेण साकं सम्बन्धः गुडपदार्थे कः धर्मः विद्यते मधुरत्वं विद्यते परन्तु रसनेन्द्रियं गुडपदार्थगतं मधुरत्वं वास्तविकं न गृह्णाति मधुरत्वं त्यक्त्वा तत्र तिक्तत्वं गृह्णाति परन्तु तिक्तत्वं कुत्र विद्यते इति पृष्टे तत्र पित्तं विद्यते किल पित्ते एव तिक्तत्वं विद्यते पित्तमिति एकं द्रव्यमिति उक्तवान् किल पित्तपदार्थे वातं पित्तं कफमिति वदामः किल तत्र तावत् पित्तपदार्थे पीतवर्णः विद्यते पित्तपदार्थे तिक्तरसः विद्यते पित्तं जास्ति न नमगे ஒரு மாதிரி வருது பாருங்க तर्हि पश्यतु रसनेन्द्रियस्य पित्तपदार्थेन साकं न सम्बन्धः पित्तपदार्थे यः दोषः विद्यते दोषः इति शब्दः मास्तु तिक्तरसः इति स्वीकुर्मः திக்தன்றது இங்கே இல்லை அதனால தான் எனக்கு அங்கே இப்போ சரியாக எடுத்து நாமே அதை சேர்த்துக்கலாம் அங்கே पित्तपदार्थे तिक्तरसः विद्यते पित्तपदार्थेनापि सम्बन्धः नास्ति रसनेन्द्रियस्य अत एव तन्निष्ठ तिक्तपदार्थेनापि सम्बन्धः नास्ति तथापि पित्तेन हेतुना एव पित्तमेव हेतुः विद्यते पित्तेन हेतुना एव अस्मिन् इदं रसनेन्द्रियं किं करोति इत्युक्ते तत्र स्वेन यत् सम्बद्धं गुणं विद्यते तन्निष्ठ मधुरत्वं तावत् त्यक्त्वा तदेव मधुरम् अन्यथा स्वीकरोति तिक्तत्वेन स्वीकरोति तिक्तत्वेन स्वीकारे
कः हेतुः पित्तनिष्ठतिक्तरसः परन्तु तेन साकम् अस्य सम्बन्धः नास्ति एवञ्च किमर्थम् एतद् दृष्टान्तः किमर्थं प्रदर्शितः इत्युक्ते यः हेतुः विद्यते तद्गतधर्मः विद्यते किल धर्मः अपि दोषं प्रति हेतुः भवति हेतुः भवति इति कारणादेव तेन साकं सम्बन्धः स्यादिति निर्बन्धः न एवञ्च श्रोत्रेन्द्रियस्य ध्वनिना साकं सम्बन्धे जाते एव जाते एव तादृशध्वनिरूपशब्दनिष्ठधर्मानुरोधेन व्यङ्ग्ये धर्मप्रतीतिः इति निर्बन्धः नास्ति புரியுதா இது கரெக்டு தானே இதில் ஒன்றும் தப்பு இல்லையே இப்போ இங்கே அந்த வரி படிச்சு பாரு யதா பித்தாதி தோஷ தூஷிதம் ரசனேந்திரியம் मधुरगतं मधुरत्वम् अगृह्णदेव मधुरं तिक्तत्वेन गृह्णाति यथा वा चक्षुरिन्द्रियं पित्तगतं पीतत्वं இங்கே என்ன தெரியுமாக்கணும் பித்த தோஷ தூஷிதம் மட்டும் சொல்லக்கூடாது நீங்கள் என்ன பண்ணணும் யதா பித்த தோஷ தூஷிதம் ரசனேந்திரியம் பித்தகதம் என்னது திக்தத்வம் அகிருண்ணதேவ அப்படி சொல்லணும் குணகதம் மதுரத்வம் திக்தத்வேன கிருண்ணாதி அப்படின்னா சரியாயிடும் ஏவம் வணக்கிய நித்தியத்வவாதி மீமாம்சகானாம் ஆமாம் வாக்கியதாண்டா கரெக்டு வாக்கிய நித்தியத்வவாதி மீமாம்சகானாம் மதே வர்ணாதிரிக்தம் பதம் வாக்கியம் ச நாஸ்தியேவ ககாராதீனாம் அயோகபத்யாத் சர்வகதத்வாச்ச இது இன்னொரு விஷயம் என்ன விஷயம் வாக்கிய நித்தியத்வவாதி மீமாம்சகாः மீமாம்சகாनां मते तत्र तावत् किमर्थम् इत्युक्ते वेदः विद्यते वेदः किं रूपः वाक्यरूपः वेदे बहूनि वाक्यानि सन्ति ते किं वदन्ति तत्र वर्णाः एव नित्याः पश्यतु वर्णाः नित्याः वर्णाः एव नित्याः इत्युक्ते किं भवति गणानां त्वा इत्युक्ते कश्चन किं वद गकारः नित्यः अकारः नित्यः नकारः नित्यः आकारः नित्यः नकारः नित्यः आकारः नित्यः मकारः नित्यः पृथक् पृथक् ये ते वर्णाः सन्ति अन्यः कश्चन कदाचित् आगत्य ग आ न आम् इति एतत् सर्वं योजितवान् एवञ्च पृथक् पृथक् वर्णाः नित्याः कदम्बपुष्पं विद्यते इदानीं कदम्बसरः इति वयं वदामः तत् नाना पुष्पाणि सन्ति दृष्ट्वा एव कश्चन किं वदेत् एवञ्च भिन्नभिन्नपुष्पाणि तत्र तत्र आसन् तत्सर्वं समाहृत्य एकं सरं कृतवान् तद्वत् किं वदेत् कश्चन वर्णाः पृथक् पृथक् आसन् वर्णान् संयोज्य एकं पदं तावत् निष्पादितवान् तदनन्तरं वाक्यमस्ति गणानां त्वा गणपतिम् इत्युक्ते गणानाम् इति एकं पदं त्वा इति एकं पदं गणपतिः इति एकं पदम् एतानि पदानि योज्य गणानां त्वा गणपतिं हवामहे कविं कवीनाम् इति एकः वाक्यम् आरचितवान् इति एवम् उक्ते किं भवति वाक्यम् असत्यं स्यात् वाक्ये पदानि अपि असत्यानि भवेयुः तर्हि वर्णः नित्यः स्यात् तर्हि वेदः नित्यः स्यात् अतः तेषां मतं किम् इत्युक्ते वाक्यं सत्यम् इति वदन्ति वैयाकरणानामेव एतद् असत्यम् एतेषां मते तावत् वाक्यं सत्यं तद्वदति वाक्यनित्यत्ववादी मीमांसकानां मते वर्णातिरिक्तं पदं वाक्यं च नास्त्येव गकारादीनाम् अयोगपद्यात् सर्वगतत्वाच्च वाक्य नित्यत्ववादी वर्णातिरिक्तं पदं वाक्यं च नास्त्येव इति कथं वदति नास्त्येव इत्युक्ते वाक्यनित्यत्व वर्णनित्यत्ववादी इति स्यात् अदिल्ल वर्णनित्यत्ववादी अदान् करेक्टाக ये मीमांसकाः तावत् वर्णाः एव नित्याः इति वदन्ति तेषां मते वर्णातिरिक्तं पदं तावत् नास्ति वाक्यातिरिक्तं च नास्ति
अयं कश्चन किञ्चित् मदम् एतत् एवं वर्णनित्यत्व अवगतं वा गकारादीनाम् अयोगपद्यात् सर्वगतत्वाच्च गकारादीनाम् अयोगपद्यात् इत्युक्ते युगपत् गकारादीनां सिद्धिः न भवति युगपत् गकारादीनां सिद्धिः न भवति यदि किञ्चित् अनन्तरं पश्यामि वा पश्य